कृपया मंचम अलंकुर्वन्तु। सम्माननीयाः अतिथयः, आदरणीयाः छात्राः, अस्य सत्रस्य विषयः अस्ति स्वतन्त्रता आन्दोलने संस्कृतस्य योगदानम्। अस्य सत्रस्य अध्यक्षतां करोति प्रोफेसर चंद्रकांत रागित महोदयः। महोदयः महात्मा गांधी अंतर्राष्ट्रीय हिंदी विश्वविद्यालये प्रतिकुलपति इति दायित्वं निर्वहति। अस्मिन् सत्रे मुख्य वक्तृपदम् अलंकरोति केंद्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य निदेशकः प्रोफेसर रमाकांत पांडे वर्यः। अधुना अहं विषय प्रतिपादनाय सम्माननीयं प्रोफेसर रमाकांत पांडे महोदयं प्रार्थयामि। विद्या विद्यत एव यत्र सततं, विद्या विद्यत एव यत्र सततं वेद्यो नयो रागिणां। यं वैद्यं मनसा प्रपद्य विषयव्यालेष्वभीका बुधाः, वेदाशेष विचारसीम विलसत् सिद्धांत भूमिः समे। विद्युत्यद्यतु हृद्यवद्यमखिलं श्रीवैद्यनाथः शिवः, श्रीवैद्यनाथः शिवः। सत्रस्यास्य सम्मान्याः अध्यक्षाः, संस्कृत भारत्याः अखिल भारतीयाः अध्यक्षाः गोपबंधु मिश्र महोदयाः, महर्षि पाणिनि संस्कृत विश्वविद्यालयस्य कुलपतयः आचार्याः विजय कुमार मेनन महोदयाः, अन्ये च सर्वे समुपस्थिताः विद्वांसः, प्रियांशच्छात्राः छात्रश्च। वस्तुतः अत्र बहवः विद्वांसः सन्ति, बहवः छात्राः सन्ति। ये तेषां नाम यदि क्रमशः अहं स्वीकरिष्यामि तर्हि व्याख्यानस्य कालः न्यूनः भविष्यति। अतः अहम् एकतन्त्रेण सर्वान् प्रणमामि। मम विषयः वर्तते अद्य स्वाधीनता संग्रामवीराः संस्कृतोपासकाः। भवन्तः जानन्ति अस्य भारतवर्षस्य निर्माणे अथवा राष्ट्रस्य निर्माणे संस्कृतज्ञानां महती भूमिका वर्तते। न केवलं भारतराष्ट्रस्य अपितु समग्रस्य विश्वस्य निर्माणे, सभ्यतायाः निर्माणे, मानवतायाः निर्माणे, अथ च प्राणिनां संरक्षणे, जनानां संरक्षणे अस्माकं संस्कृतज्ञानां महती भूमिका वर्तते इति कापि अतिशयोक्तिः नास्ति। भवन्तः जानन्ति अस्माकं ये आचार्याः सन्ति ते सर्वे भवन्तु सुखिनः इति वदन्ति, आनो भद्राः इति वदन्तु। केवलं भारतीयाः सुखिनः भवन्तु अथवा भारते यः कोऽपि सुखी भवतु, कश्चन ग्रामविशेषः जनविशेषः सुखी भवतु इति तेषां कुत्रापि उल्लेखः तैः न कृतः। समग्र विश्वस्मिन्नपि विश्वे शान्तिः भवेत्, सर्वे सुखिनः सन्तु इत्येव अस्माकं ऋषीणां महर्षीणां चिन्तनं वर्तते। एतद् विचार्य अस्मासु बहवः जनाः आक्रमणं कृतवन्तः। आगत्य दृष्टवन्तः अयं देशः अतीव शान्तः वर्तते, अतीव धनवान् देशः वर्तते, अतः अस्माकं धनहरणे शान्तिहरणे तेषां प्रवृत्तिः जाता। सर्वत्र न गच्छामः। आङ्ग्लानामपि तथैव प्रवृत्तिः अत्र आदौ व्यापारार्थम् अभवत्। भवन्तः जानन्ति ते केवलम् आदौ व्यापारार्थम् अत्र आगताः, अनन्तरं भिक्षुपादप्रसारन्यायेन तैः साम्राज्यम् अत्र स्थापितम्। इतिहासे एतत् प्रसिद्धं वर्तते। संस्कृतज्ञाः एतत् सर्वं सम्यक्तया प्रतिपादयन्ति। भवन्तः पश्यन्तु, A.R. राजराज वर्मा महोदयः
तत्र किं लिखति भिक्षु पाद प्रसार न्यायेन AR राजराजवर्मा केरल देशीयः अस्ति तस्य आंग्ल साम्राज्यम इति एकं महाकाव्यं वर्तते तत् महाकाव्यम् अद्यापि मलयालम लिप्याम् अस्ति तो सः लिखति आंग्लानां प्रतापश्च मंद मंद मदीप्यत बालातप इव प्रातः सुसार विहितेम्बरे विद्येव दुर्विनीतानां सिद्धिस्त्रीनियुरागिणां वणिजां प्रभु वणिजाम् इति वदति ते वणिज व्यापारार्थम् आगताः आसन् अतः ते ये वणिज्जनाः आसन् तेषां दुर्विनीतानां सिद्धिस्त्रीनियुरागिणां प्रभुशक्तिः कापथान् अभजत् क्षणान् आस्थाय कोणानि भिक्षुपाद प्रसारण न्याय मथाचरन्तः शनै शनैरर्जित भूविभागाः समारुरुक्षं परमं पदं ते परमं पदम् अर्थात् साम्राज्यं ते प्राप्तवन्तः तेषां साम्राज्य प्राप्त्यनन्तरं किमभवत् एते सर्वप्रथमम् आङ्ग्लदेशीयाः ये शासकाः ब्रिटेन देशे ये निवसन्तः आसन् ते 1774 1774 मध्ये वारेन हेस्टिंग नामानं कमपि नायकीकृत्य अत्र प्रेषितवन्तः तस्य आसीत् कश्चन संस्कारः संस्कृतस्य भारतीय संस्कृतिं प्रति तस्य अनुरागः अपि आसीत् अतः सः पंडितान् समाहूय बहूनां ग्रन्थानां प्रणयनं कारितवान् तत्र 21 भागेषु प्रकाशितः विवादार्णव सेतुः इति ग्रन्थः अद्यापि एशियाटिक सोसाइटी मध्ये कलकत्ता नगरे सुरक्षितं वर्तते भवन्तः तत्र द्रष्टुं शक्नुवन्ति भारतीय न्याय व्यवस्था तदानीं भारतीय धर्मशास्त्रानुसारेण चलति स्म वारेन हेस्टिंग् महोदयेन राजभाषा संस्कृतं राजभाषात्वेन अङ्गीकृता अनन्तरं 10 वर्षानन्तरं सः गतः तदनन्तरं ये आगताः तैः भारते दृष्टं यत् एते तु शान्ताः सन्ति अत्र कोऽपि कोलाहलः न भवति अतः यदि एतेषु समग्रतया अस्माकम् अधिकारः भविष्यति तर्हि अस्माकं साम्राज्यं सुरक्षितं भविष्यति यदि भवत्सु अस्माभिः अधिकारः करणीयः तदर्थम् आदौ किं करणीयं भवति आदौ भवतां भाषायाः विनाशः तदनन्तरं भवतां साहित्यस्य विनाशः स्वयमेव भविष्यति साहित्यस्य विनाशानन्तरं संस्कृतेः नाशः संस्कृतेः अनन्तरं या सन्ततिः उत्पद्यते स्वकीयं किमपि न जानाति अनन्तरं वयं परतन्त्राः भवामः अस्माकं सन्ततिः परतन्त्रा भवति अतः 18 शतकस्य प्रारम्भे आङ्ग्लाः किं कृतवन्तः संस्कृते प्रहारं कृतवन्तः संस्कृतस्य मृतभाषात्वम् उद्घोषितवन्तः अस्मिन् उपनिवेशवादस्य युगे संस्कृत उपयोगे योग्या भाषा नास्ति इति ते प्रतिपादितवन्तः अनन्तरं मैकाले महोदयस्य नीतिः अपि आगता तत्र संस्कृतज्ञानां कथं वर्तते अग्रिमं किमस्ति तदनन्तरं संस्कृतज्ञाः एकम् आन्दोलनम् आदौ तु पत्रं प्रेषितवन्तः विल्सन एच विल्सन महोदयः यः आसीत् तदानीम् ऑक्सफोर्ड विश्वविद्यालये संस्कृत विभागाध्यक्षपदं सः अलङ्करोति स्म सः वस्तुतः कलकत्ता नगरात् काशीतः पुणे नगरतः गत्वा तेषां पण्डितानां श्रीचरणेषु उपविश्य शास्त्राणाम् अध्ययनं कृत्वा सः ब्रिटेन देशे आसीत् आंग्ल शासने भारते तस्य महान् प्रभावः आसीत् अतः प्रेमचंद्र तर्कालङ्कारः आदौ पूर्वमेव प्रेमचंद्र तर्कालङ्कारः यः अयं वर्तते सः तस्य गुरुः आसीत् यदा एते संस्कृतं निस्सारितवन्तः मूलधारायाः बहिष्कृतवन्तः तदा सः पत्रं लिखितवान् विल्सन महोदयाय गोलस्त्रीर्दीर्घिकायाः पूर्वमेव गोलस्त्रीर्दीर्घिकायाः बहुविटपितले कालिकत्ता नगर्यां निसंगो वर्तते संस्कृत पठन गृहाख्यः कुरंगः कृशांगः हंतुम तम धीरचित्तम विधृत खर सरो मेकले मेकले अर्थात मैकाले मेकले व्याधराजः साधु ब्रूते भो भो विलसन महाभाग मां रक्ष रक्ष इति एकं पत्रं प्रेमचंद्र तर्कालङ्कारेण बद्धं पत्रं विल्सन महोदयाय प्रेषितं बहूनि पत्राणि सन्ति अहं समयाभावात् अत्र एकस्य उल्लेखं करोमि अध्यापकानां शिष्येषु अधिका प्रीतिः भवति पुनः मित्रेषु भवति तस्य मनसि एतदेव आसीत् अयं 35 उत्तर 18 शतके
अप्रैल मासे 7मे दिनाङ्के इदं पत्रं लिखितम् अभवत्। कलकत्ता गजेटियर् इति यद् वर्तते तदानीं चलति स्म पत्रं, तत्र एतत् प्रकाशितमपि वर्तते। अनन्तरं विल्सन् महोदयः किमपि न अकरोत् अग्रिमं, सः लिखति निष्पीड्यापि परं पदाहति सतैः शश्वत् बहु प्राणिनां संतप्तापि करैः सहस्र किरणेनाग्निस्फुलिङ्गोपमैः छागाद्यैश्च विचर्वितापि सततं भ्रष्टापि कुद्दालकैः दूर्वाणां नियते कथापि निद्रां धातुर्दया दुर्बले इति प्रत्युत्तरम् एवं वर्तते। यदि संस्कृत भाषाया वर्तते सा दूर्वावत् वर्तते, अतः संस्कृतस्य कुत्रापि हानिः न भवितुमर्हति, संस्कृतं सर्वदा भविष्यत्येव इति विल्सन् महोदयः कथञ्चित् चाटु पत्रं लिखित्वा तोषितवान्। आङ्ग्लान् किमपि न सः उक्तवान्, यतोहि तस्मिन् षड्यन्त्रे सोऽपि सम्मिलितः आसीत्। भवन्तः जानन्ति, शत्रुः यः वदति अहं भवतः शत्रुः, तेन भवान् सावधानेन भवितुमर्हति, किन्तु यः मित्रीभूय भवत् प्रहरति तेन सः महतीं हानि उत्पादयति। तो केचन अस्माकं तादृशाः अपि आङ्ग्लमित्राणि आसन्, ये मिलित्वा संस्कृतस्य विनाशं कुर्वन्तः आसन्। तत्र ए.बी. कीत् प्रभृतयः ये इतिहासकाराः सन्ति तेपि सम्मिलिताः आसन्। ते सर्वदा अलिखन्ति यत् भवतां भारतीयानाम् अतीतः स्वर्णयुगः आसीत्, अतीतकालः, भवन्तः वेदानां साक्षात्कारं कृतवन्तः, सर्वं कृतवन्तः इति सत्यं, किन्तु इदानीं भवतां हस्ते किमपि नास्ति। अस्माकं कीदृशी निन्दा संस्कृत साहित्यस्य इतिहासे अथवा आङ्ग्लैः प्रणीतेषु ग्रन्थेषु भवद्भिः द्रष्टुं शक्यते यत् केवलं भारतीयानां निन्दा, भारतीयसाहित्यस्य निन्दनं वर्तते। ते वदन्ति यत् प्रथमशतकानन्तरम् अत्र केवलं भाष्याणि लिखितानि, मूलं किमपि न लिखितं। तैः नीलकण्ठदीक्षितादयः, पण्डितराज जगन्नाथादयः, नागेशभट्टादयः केऽपि न विलोकिताः आसन् इति अहं चिन्तयामि। एवं लिखित्वा ते कथञ्चित् अस्माकं निन्दनं कृतवन्तः। तदनन्तरं संस्कृतं चाविता, राजभाषा पदाच्चाविता। अथ च तस्मिन् काले मैकाले महोदयानां यदा इयं नवशिक्षानीतिः समागता, तदा केवलं 8,000 गुरुकुलानि, टोल् इति बङ्गदेशे यानि उच्यन्ते स्म, तानि 8,000 केवलं बङ्गप्रदेशे पिहितानि अभवन्। समग्रे राष्ट्रे कियन्ति आसन् इति पश्यन्तु भवन्तः। एतादृशं जातम्। अनन्तरं पण्डितानां प्रयासः संस्कृतरक्षणाय प्रारब्धः। अद्य संस्कृत भारती यत् करोति तत् वस्तुतः तदा तादृश तपस्विनी पंडितैः आरब्धं। ते एकाकिनः भवन्ति स्म, यतोहि तदानीम् आङ्ग्लसाम्राज्यम् आसीत्, कोऽपि आङ्ग्लानां विरुद्धं किमपि वक्तुं न शक्नोति स्म। तथापि एते सूर्यनारायणशर्मणः एकं पत्रं पठन्तु भवन्तः। भो, इयं संस्कृतभाषापक्षतः भवत्सु निवेदनं प्रकाशितमासीत्। भो भो भारतभूमिजाः शृणुतु मे दीनां मुहुः प्रार्थनां, कस्मान् मामपहाय पूर्वपुरुषैः सस्नेहमासेविताम्, काव्यन्यैव नवा नवा प्रतिदिनं भाषा समाश्रियते, किं पत्नीं परिणीय सभ्यपुरुषैः माता समुत्सार्यते इति। एतादृशी पत्न्या सह विवाहं कृत्वा कोऽपि मातुः तिरस्कारं करोति वा इत्येवं पंडिताः लिखितवन्तः। टी गणपतिशास्त्रिणः ये अतीव प्रसिद्धाः विद्वांसः, तेषामपि एकं काव्यमस्ति। अद्यतनी संस्कृत भाषा कीदृशी भवेत्, प्रायेणाद्य प्रथितधिषान् बालकान् अस्मदीयान् दर्शं ददति कथमप्याङ्ग्लानां कलायै, अभ्यस्यन्तोऽप्यतिपरिमितो नोत्सहन्तेऽप्यमुष्यां, तस्मादस्मिन् जगति समये क्षीयते संस्कृतागी। एवं प्रकारकाणि पद्यानि लिखित्वा तैः विज्ञान चिन्तामणि इत्यादि पत्रिकासु, तदानीन्तन पत्रिकाष्वेव एतत् साहित्यं प्राप्यते, अन्यत्र कुत्रापि प्रकाशितं नास्ति। एवं एतादृशः प्रयासः तैः समाचरितः। अनन्तरं तो एवं यदा चलति स्म, तो ये संस्कृतज्ञाः आसन्, तेषां मया द्विविधा विभागः कृतः वर्तते। एके आसन् यत् ये वस्तुतः साक्षात् संग्रामे, स्वतन्त्रता संग्रामे भागं गृहीतवन्तः। अपरे आसन् ये साहित्यलेखनेन स्वातन्त्र्य संग्रामस्य स्वातंत्र संग्रामे क्रांतिवीराणां प्रोत्साहनं कृतवन्तः।
तो भवन्तः पश्यन्तु, अग्रे आगच्छतु। तदानीं वस्तुतः अस्माकं संस्कृतविरुद्धः आङ्ग्लानां दुरभिमानः किमर्थमासीत्? संस्कृतनाशात् संस्कृतिनाशः। संस्कृतिनाशानन्तरम् एते भारतीयाः स्वमूलं न ज्ञास्यन्ति, अतः भारतं सर्वदा अस्मदीयं भविष्यति इत्येव तेषाम् आसीत्। अतः शिक्षार्थं यो हि धनराशिः कल्पितः आसीत्, स सर्वोऽपि धनराशि आङ्ग्लभाषायाः प्रचाराय अथ च पारसीकधर्मस्य ईसाईधर्मस्य प्रचाराय तैः दत्तं। तदपि कलकत्ता गजेटियर् इत्यादौ भवद्भिः द्रष्टुं शक्यते। तो एतेषाम् अग्रे गच्छतु। एते एवं कृतवन्तः। तदनन्तरम् आङ्ग्लानां विरोधकर्तारः ये संस्कृतमनीषिणः सन्ति, तेषु अग्रगण्याः सन्ति स्वामी दयानन्द सरस्वती पादाः, आर्य समाजस्य संस्थापकाः एते आसन्। ते उक्तवन्तः, वस्तुतः बहूनां पण्डितानां नामानि मया त्यक्तानि सन्ति। यदा बङ्गप्रदेशे गुरुकुलानि विहितानि, तदनन्तरं तत्र 17 पण्डिताः तस्मिन्नेव दिने आत्माहुतिं दत्तवन्तः। तेषां नाम अद्यापि मिलति। अथ च कैलासचन्द्र दत्त सदृशः कश्चन 15 वर्षीयः किशोरः, यः संस्कृत महाविद्यालयस्य छात्रः आसीत् कलकत्ता नगरे, सः जनान् समाहूय आन्दोलनं कृतवान्। अनन्तरं सोऽपि पाशदण्डेन, फांसी इति यद् भवति, तो अहं चिन्तयामि स्वतन्त्रता संग्रामे प्रथमः पाशदण्डेन दण्डितः संस्कृतछात्रः वर्तते कैलासचन्द्र दत्तः, यस्य नाम इतिहासे न श्रूयते। 37-उत्तर-18 शतके 7 मई मासस्य 7 दिनाङ्के यदि कलकत्ता गजेटियर् प्रकाशितं तत्र तस्य उल्लेखः वर्तते। तेन अन्तिमक्षणे लिखितं पत्रमपि तत्र मुद्रितं वर्तते। अत्रापि मया कुत्रचित् दत्तमस्ति। तो दयानन्द सरस्वती पादाः आसन्। अनन्तरं लोकमान्य बालगङ्गाधर तिलक पादाः आसन्। एते महान्तः संस्कृतज्ञाः, भवन्तः जानन्ति। ते गीतायां भाष्यं लिखितवन्तः। एतत् सर्वं तु अस्त्येव। एतैः लिखितानि अपि संस्कृतकाव्यानि मया लब्धानि, यद्यपि संस्कृतसाहित्यस्य इतिहासकृद्भिः एतेषां सुकवित्वेन कुत्रापि उल्लेखः न कृतः, किन्तु एतैः संस्कृतभाषायां मातृविलापः इति एकं काव्यं लिखितं वर्तते। प्रसमीक्ष्य सुतं गुणालयं विधिना संहृत जीवनं पुरा, जननी निपपात दुःखिता चरणौ धरणौ मोह वसंगता भृशम् इति एतेषां काव्यं यदस्ति, बहु दीर्घं काव्यं वर्तते। खण्डकाव्यत्वेन अस्माभिः अङ्गीकर्तुं शक्यते। तत् काव्यम् एतैः लिखितम्। अत्र यस्याः मातुः पुत्रः दिवङ्गतः आसीत्, पाशदण्डेन यः दण्डितः आसीत्, तादृश्याः मातुः विलापः अत्र वर्णितः वर्तते। पुनः खलवन्दना अपि कृता वर्तते। खल शब्देन अत्र आङ्ग्लाः गृहीताः। लोकमान्य स्वामी श्रद्धानंद सरस्वती पादानां योगदानं भवन्तः जानन्त्येव। अनन्तरं पंडित श्यामजी कृष्ण वर्मा, यः लंदन नगरे निवसति स्म, पुनः लंदनतः पेरिस नगरं गतवान्, पेरिसतः जिनेवा नगरं गतवान् स्विट्जर्लैण्ड् देशे। अनन्तरं तस्य सः विदेशभूमेः एव, वस्तुतः परदेशभूमेः एव अत्र भारते क्रान्तिकारिणां प्रोत्साहनं करोति स्म, तेषां साहाय्यं करोति स्म, तेषां सर्वविधं साहाय्यं करोति स्म। तद् यद् इण्डिया हाउस् तत्र स्थापितम् अभवत् एतेन महापुरुषेण। अनन्तरं आङ्ग्लाः यदा ज्ञातवन्तः यत् अयम् एवं कुर्वन् अस्ति, तदनन्तरं सः ज्ञातवान् यत् मम कथञ्चित् अत्र निग्रहणं भवितुमर्हति। अतः लंदन नगरं परित्यज्य पेरिस नगरं गतवान्। यतोहि तावत् पेरिस नगरेण सह ब्रिटेन् देशस्य अभियुक्त प्रत्यर्पण सन्धिः न आसीत्। अनन्तरं एते तदपि कृतवन्तः। तदनन्तरं सः जिनेवा नगरं गतवान् पत्न्या सह। तत्र उभयोः मृत्युः अभवत्। अनन्तरम् अस्माकं प्रधानमन्त्रिणा नरेन्द्र दास मोदी महोदयेन यदा ते मुख्यमंत्री पदे गुर्जरे आसन्, तदा एतेषाम् अस्थिकलशम् आनीय तत्र कच्छ नगरे स्थापितं तेषां ग्रामः वर्तते। तत्रैव पंडित श्यामजी कृष्ण वर्मा विश्वविद्यालयः अपि स्थापितः अभवत्। एतेषां ग्रामः अद्य क्रान्तितीर्थत्वेन प्रसिद्धः वर्तते। श्रीपाद दामोदर सातवलेकर महोदयानां नामानि भवन्तः जानन्त्येव।
कीदृशाः ते विद्वांसाः आसन् अथ च वेदेषु यैः भाष्यं लिखितं तैः हिंदी भाषायाम् अथवा अन्यासु भाषासु एतेषां कार्यमासीत् आसीत् वेदे अथवा अस्माकं शास्त्रेषु यः राष्ट्रवादः वर्तते तस्य प्रचारं प्रसारम् एते कुर्वन्तः आसन्। केसरी पत्रं यदासीत् लोकमान्य तिलकपादानां तत्र प्रायशः तेषां लेखाः प्रकाश्यन्ते स्म। तो विश्ववृत्तान्तः इति कश्चन मराठी भाषापत्रम् आसीत्। तत्र एतैः वैदिक प्रार्थना की तेजस्विता इति राष्ट्रवादमाश्रित्य लेखः लिखितः। तत्र अन्यत् किमपि नासीत्। अथर्ववेदस्य पृथ्वी सूक्तम् आश्रित्य एव तैः लेखः लिखितः आसीत्। आङ्ग्लाः यदा पठितवन्तः तदा अयं राष्ट्रवादं प्रचारयति इति कृत्वा दामोदर सातवलेकर महोदयोऽपि बन्दीकृतः तैः। पुनः सः इतः परित्यज्य हैदराबाद नगरं गतवान्, हैदराबाद नगरात् लाहौर नगरं गतवान्, लाहौर नगरात् पुनः अत्र आगतः। शताधिक वर्षाणि आयुः सः लब्धवान् इति तेषामासीत्। पुनः विनायक दामोदर सावरकर महोदय नाम भवन्तः जानन्ति। केचन वदन्ति एते संस्कृतज्ञाः नासन्, किन्तु एतेषामपि संस्कृते श्लोकाः मया दृष्टाः। एतेषामेव समग्रः यः भागः प्रकाशितः वर्तते तत्र काश्चन संस्कृतकविताः एतैः लिखिताः प्रकाशिताः सन्ति। एते किं कृतवन्तः राष्ट्रस्य कृते इति भवन्तः जानन्ति एव। तदनन्तरं लाला हरदयालः आसीत्। लाला हरदयालः देहली नगरे जन्म लब्धवान्। सेंट स्टीफेन्स महाविद्यालयात् संस्कृते BA कक्षाम् उत्तीर्य पंजाब विश्वविद्यालयात् PhD कृत्वा सेंट फ्रांसिस्को विश्वविद्यालये प्राध्यापकत्वं स्वीकृतवान्। ततः भारत मातुः सेवाम् आरब्धवान्। क्रान्तिकारी सोऽपि अन्यतमः आसीत्। अनन्तरं तत्रैव तस्य मृत्युः अभवत्। स्वामी सहजानंद सरस्वती महोदयः एतेषां नाम आदौ नवरंग इति नाम्ना अस्य प्रसिद्धिः आसीत्। अयं काशीं गत्वा दण्डं गृहीतवान्। अनन्तरम् अयं दृष्टवान् यत् लोकमान्य बालगङ्गाधर तिलकानां प्रभावेण अयं देशसेवायाम् आगतः आसीत्। अयं दृष्टवान् यत् यावत् सर्वे श्रमिकाः, सर्वे कृषकाः, सर्वे जनाः एकत्रीभूय आङ्ग्लानां विरोधं न कुर्वन्ति तावत् वस्तुतः अस्माभिः साफल्यम् अधिगन्तुं न शक्यते। अतः अयं दण्डं गृहीत्वापि वस्तुतः कृषक आंदोलने किसान आंदोलन के जनक सहजानंद सरस्वती पादाः किसान के आंदोलन के जनक इति रूपेण स्मर्यन्ते। एतेषां नाम्नापि गाजीपुर नगरे उत्तर प्रदेशे सहजानंद सरस्वती महाविद्यालयः उद्घाटितः वर्तते। एतेपि बहु कष्टं सोढवन्तः तत्र कारालये। अनन्तरं बहवः सन्ति। पन्नालाल जोशी महोदयः, विष्णुदत्त शुक्ल महोदयः अग्रे आगच्छन्तु। पुनः क्षेत्रे चंद्र चट्टोपाध्यायः इलाहाबाद विश्वविद्यालये आसन्। महान्तः विद्वांसः। सुभाष चंद्र बोस महोदय सह तेषां मैत्री आसीत्। तैः कथं पत्र व्यवहार माध्यमेन तदानीं कथम् अस्माभिः स्वतन्त्रता आन्दोलनं चालनीयम् इति परामर्शः क्रियते स्म। एतेषां तानि पत्राणि सुभाष क्षेत्रेश संवादः इति नाम्ना बहुपूर्वं प्रकाशितम् अभवत्। एतेषां पुत्री क्षेत्रेशचन्द्र चट्टोपाध्याया नाम या पुत्री आसीत्, सा सम्पादिका। तत् कथञ्चिदेव मया लब्धम्, अद्यत्वे न मिलति। पुनः त्र्यम्बक भण्डारकर महोदयाः अतीव प्रसिद्धाः विद्वांसः। ते अत्र महाराष्ट्रे आसन्। अनन्तरं काश्यां वसंत महिला महाविद्यालये तेषां नियुक्तिः जाता। ते बहुवारं कारालयं प्रेषिताः स्वतन्त्रता संग्रामार्थं। तथैव हीरालाल शास्त्री, क्षेमानन्दः, अयं क्षेमानन्दः अनन्तरं भगवद्दास इति नाम्ना प्रसिद्धः अभवत्, भगवताचार्य इति नाम्ना प्रसिद्धः अभवत्। स्वामी दयानंद दिग्विजयम् इति महाकाव्यं तेन प्रणीतं वर्तते। अथ च विवेकानन्दादि महापुरुषान् आश्रित्य काव्यानां प्रणयनम् अयं कृतवान्। पुनः सर्वतोधिकम् अयं रामानन्दे संप्रदायेपि दीक्षितो भूत्। तदनन्तरं रामानंद दिग्विजय नाम्ना पुस्तकं तेन प्रकाशितं। तो फतः सिंहः राजस्थाने महान्तः प्राच्य इतिहासस्य विद्वांसः आसन्। तेषाम् अयं सहाध्यायी आसीत्। एते फतः सिंह महोदयः एतेषां जीवन विषये बहु किमपि लिखितवन्तः। संस्कृत साहित्ये प्रसिद्धं वर्तते। दुर्गादत्त त्रिपाठी अयमपि महान् संस्कृतज्ञः, क्रान्तिकारी। अथ च स्वतन्त्रता
स्वाधीनता संग्रामे कृत सहायः मनीषी वर्तते। भगवती चरण बोहरा विषय भवन्तः जानन्त्येव। अनन्तरं चन्द्रशेखर आजादः चन्द्रशेखरः 15 वर्षीयः। सः काश्यां राजकीय संस्कृत महाविद्यालयस्य छात्रः आसीत्। मध्यमा कक्षायाम् अधीयानः मन्मथ दासगुप्त आदीनां साहाय्येन तेन संस्कृत छात्र संघर्ष समितिः निर्मिता। अनन्तरं तेन यत् कृतम् इतिहासे प्रसिद्धं वर्तते, किन्तु कुत्रापि कोऽपि न लिखति यदयमपि संस्कृत छात्रः आसीत्। भगत सिंहः चन्द्रशेखर आजादस्य मित्रेषु अन्यतमः आसीत्। कोऽपि न वदति यदयं संस्कृत छात्रः आसीत्, किन्तु अस्य गुरुः उदयवीर शास्त्री तेन प्रणीतं न्यायभाष्यं वर्तते। न्यायभाष्यस्य भूमिकायां सः प्रतिपादयति यत् आदौ अयं तत्र पठति स्म आङ्ग्लानां महाविद्यालये, किन्तु यदा दयानन्द सरस्वती पादानां साहाय्येन तत्र नेशनल महाविद्यालयः उद्घाटितः, अथ च संस्कृतस्य शिक्षणम् आरब्धं, तदा तेषां कक्षायां भगत सिंहः पठति स्म। पठन काले एव तेन स्वतंत्रता संग्रामे भागः गृहीतः। अनन्तरं लाहौरतः सः प्रेषितः कानपुर नगरं गणेश शंकर विद्यार्थिनां साहाय्येन सः तत्र कार्यं कृतवान् इति अस्ति। धूलजी भावसारः अत्रत्यः महाराष्ट्रदेशीयः। अस्यां पुस्तिकायाम् एतेषां किञ्चित् दत्तवान्। वेङ्कटेश पारीकः। अनन्तरम् अग्रे गच्छन्तु। प्रभुदयालु अग्निहोत्री विवेक महोदयः यः कश्मीर फाइल इति चलचित्रस्य निर्माणं कृतवान्, तस्य पिता वर्तते प्रभुदयालु अग्निहोत्री। अयं सागर विश्वविद्यालयात् लब्ध PhD उपाधिः वर्तते। जबलपुर विश्वविद्यालयस्य कुलपतिः अपि आसीत्। तत्र संस्कृत विषयस्य प्राचार्यः आसीत्। असहयोग आन्दोलने तेन भागः गृहीतः। एतदपि कारागार यात्रा अपि कृता, बहुदण्डितः। अनन्तरं पुनः ते स्वातंत्र संग्रामे बहु कार्यं कृतवन्तः, भवन्तः द्रष्टुं शक्नुवन्ति। विद्यानिधि पाण्डेय महोदयः इदानीं यावत् अस्माकं सम्मुखे आसन्। तैः लिखिता दृष्टा स्वातंत्र संग्रामः इति पुस्तकम् अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयात् रजत जयन्ती समय प्रकाशितः। स ग्रन्थः भवद्भिः द्रष्टुं शक्यते। एवमेव स्वामी निरञ्जन देव तीर्थाः ये शंकराचार्याः आसन्, ते चन्द्रशेखर शास्त्री इति नाम्ना पूर्वं प्रसिद्धाः आसन्। ते चन्द्रशेखर शास्त्री रूपेण स्वतंत्रता संग्रामे भागं गृहीतवन्तः, कारागारं गतवन्तः। तैः अपि छात्रसेना निर्मिता आसीत्। अनन्तरं गिरिराज शास्त्रिणः राष्ट्रीय स्वयंसेवक संघस्य महान्ता भक्ताः आसन्। जयपुरे भारती भवने ते निवसन्ति स्म। मयापि तेषां श्रीचरणानां दर्शनं कृतं। भारती पत्रिकायाः आजीवनं प्रबन्ध सम्पादकाः ते आसन्। ते छात्रजीवनात् स्वातन्त्र्य संग्रामस्य सेवां कृतवन्तः। एवमेव लादूराम जोशी तथैव गोपीनाथ कविराज महोदयानां नामानि। एते साक्षात् तु भागं न गृहीतवन्तः गोपीनाथ कविराज महोदयाः, किन्तु स्वतन्त्रता संग्रामे सैनिकाः भागं स्वीकुर्वन्ति स्म, तेषां रक्षणं कुर्वन्ति स्म। कुत्र एतेषां निवासः भवेत्, आरक्षिदलेभ्यः कथम् एतेषां रक्षणं भवेत् इति एते कल्पयन्तः आसन्। एवं स्वतंत्रता संग्रामे संस्कृत छात्राणामपि महती भूमिका आसीत्। तदानीं काश्यां बंगदेशे अथ च महाराष्ट्रादौ एतत् सर्वं मया अत्र प्रतिपादितं वर्तते अस्मिन् ग्रन्थे अतीव संक्षेपेण। अग्रे चलन्तु। पुनः आङ्ग्लशासनं विरुद्धं विरचितं संस्कृत साहित्यं वर्तते। तत् संस्कृत साहित्यं वस्तुतः तदानीम् अतीव चौर्येण प्रकाश्यते। यतोहि यदि कोऽपि लिखति चेत् तद्विरुद्धं तर्हि सः कारागारे पातितः भवति स्म, अथ च तत्साहित्यमपि प्रतिबन्धीक्रियते स्म। तत्र रामनाथ तर्करत्न महोदयाः ये आसन्, तैः एक पारिजात हरण नाम्ना एकं महाकाव्यं लिखितं। तत्र प्रतीकरूपेण यथा पारिजातं नीत्वा इन्द्रः गच्छति, पुनः भगवान् श्रीकृष्णः भूमौ आनयति, तद्वत् इन्द्ररूपेण सः चित्रित आङ्ग्लदेशीयाः चित्रिताः सन्ति। अथ च अस्माकं ये स्वातन्त्र्य संग्रामवीराः सन्ति तान् सः उपदिशति यत् भवद्भिः तथा करणीयम्। एवम् अस्माकं ये पुराणेषु यानि पात्राणि सन्ति तानि उपजीव्य एतैः महाकाव्यं लिखितम्। अखिलानन्द सर महोदयैः तथैव भगवदाचार्य महोदयः
माधव हरि अणे महोदयः तस्य महाराष्ट्रदेशीयः आसन्। तिलक यशोर्णवः तेषाम् अतीव विस्तृतं महाकाव्यं वर्तते। ते तिलक महोदयानां प्रेरणया स्वयमपि स्वातन्त्र्यसङ्ग्रामे भागं गृहीतवन्तः। अस्य कारागारेपि बहुदिनानि उषित्वा पुनः बहिरागताः। तो तिलक यशोर्णवे वस्तुतः तेषां कीदृशं स्वरूपम् आसीत् तिलकपादानाम् इति भवन्तः द्रष्टुं शक्नुवन्ति। भगवदाचार्य क्षेमानन्दः एव भगवदाचार्यरूपेण प्रसिद्धः। अनन्तरम् उमापति शर्म द्विवेदी अयं काश्याम् आसीत्। अनेनापि तथैव महाकाव्यं लिखितं। श्रीपाद शास्त्री हसूरकर पादानां पृथ्वीराज चाह्वाण विजयम् इति गद्यकाव्यं प्रसिद्धं वर्तते। तत् सोऽपि प्रतीकमाध्यमेन एतत् सर्वं प्रतिपादितवान्। एवमेव गंगा प्रसाद उपाध्यायः वर्तते। रामावतार सर्माणः काश्यां यत्र अस्माकं मित्रमणयः गोपबन्धुमिश्राः कार्यं कुर्वन्तः सन्ति तत्र प्रथमे विभागाध्यक्षाः आसन्। तैः भारतगीतिका इति काव्यं लिखितं तदानीं क्रान्तिकारिणां प्रेरणार्थं। तत् काव्यं प्रकीर्ण प्रबन्धाः इति नाम्ना यत् प्रकाशितं वर्तते मिथिला शोध संस्थानात् तत्र प्रकाशितम् अस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। एवमेव मूलशङ्कर माणिकलाल याज्ञिकाः एते आसन् गुर्जर प्रदेशीयाः। एतैः छत्रपति साम्राज्यं प्रताप विजयम् अथ च संयोगिता स्वयंवरम् इति त्रीणि नाटकानि लिखितानि। एतेषां नाटकानां मञ्चनं भवति स्म। राणा प्रतापादीनां व्याजेन स्वातंत्र संग्रामाय एते सैनिकान् प्रेरयन्ति स्म एवम् आसीत्। पुनः हरिनन्दन भट्टाः एतेपि कर्णाटक देशीयाः आसन्। गंगाधर शास्त्रिणः ये काश्याम् अतीव प्रसिद्धाः पंडिताः साक्षात् विश्वनाथावतारत्वेन ये अङ्गीक्रियन्ते स्म तेषाम् एते शिष्याः आसन्। एतैः अपि बहु साहित्यम् आङ्ग्लानां विरुद्धं लिखितम्। अग्रे आगच्छतु। अनन्तरं नारायणपति पंचानन्तर्क रत्न महोदय प्रणीतं वर्तते। अमर मंगलम इति नाटकम् अस्ति। अमर मंगल नाटकं राणा प्रतापस्य पुत्रम् अमर सिंहम् उपजीव्य प्रणीतं वर्तते। राष्ट्र रक्षायै तैः किं किं कृतं किं किं सोढं तथापि स्वातन्त्र्यं न त्यक्तं तेन इति सर्वं पंचानन्तर्क रत्न महोदयैः लिखितम्। अयं पंचानन्तर्क रत्न महोदयः एतद् नाटकानन्तरं लेखनानन्तरं कारागारे पातितः। तदानीम् अप्पाय शास्त्री महोदयः संस्कृत चन्द्रिकायाः पंचम वर्षस्य 11 अंके एतद् विरुद्ध बहु किमपि लिखितवन्तः। तदनन्तरं तेपि कारागारे पातिताः। अप्पा शास्त्रिणां प्रसङ्गः आगमिष्यति तर्हि अहं कथयिष्यामि। पुनः चित्तिगुड्डूर वरदाचार्य महोदयानाम् अपि अवदानं वर्तते। मेधाव्रताचार्याः आसन्। एते हरिदास सिद्धान्त वागीशाः एतेपि कलकत्ता नगरे आसन् बङ्गदेशीयाः। एतैः प्रताप चरितं मेवाड़ प्रतापम् इति नाटकं लिखितं। तत्र तस्य प्रतिग्रामं मञ्चनम् अभवत्। राणा प्रतापस्य चरितम् उपजीव्य स्वातन्त्र वीराः ये आसन् ते प्रोत्साहिताः एतैः। भूमिकायाम् एते स्वयं लिखन्ति। ब्रह्मश्री कपाली शास्त्री एवमेव वर्तते। वासुदेव द्विवेदी शास्त्री अयमपि काश्याम् आसीत्। एतेपि असहयोग आन्दोलने भागं गृहीतवन्तः। 240 शतके कारागारे पातिताः। अंबिकादत्त व्यासैः शिवराज विजयं लिखित्वा क्वाद्य मंदिरे मंदिरे घंटानादः इत्यादिकं लिखित्वा शिवाजी वीरस्य चरितं वर्णयित्वा स्वातन्त्र्य संग्राम सैनिकानां एते उत्साहवर्धनं कृतवन्तः। अनन्तरम् A.R. राजराज वर्मा एतेषाम् एकं गीर्वाण वाणी विजयम् इति नाटकं वर्तते। पूर्वस्मिन् वर्षे अस्माभिः तस्य मञ्चनमपि कृतं। तो संस्कृते कथम् आङ्ग्लभाषा आगत्य राज्यं करोति इति तत्र बहु सम्यक्तया प्रदर्शितं वर्तते। पौराणिक शैल्या संस्कृत भाषा स्वदुःखं नीत्वा ब्रह्मणः सविधे गच्छति। ब्रह्मा च आङ्ग्लीम् आह्वयति। हौणी इति शब्देन तत्र आङ्ग्लभाषा लिखिता वर्तते। अनन्तरम् उभयोः विवादः भवति। आङ्ग्ली संस्कृत भाषाणां दोषान् निरूपयति। नारदः आगत्य तत्र संस्कृत आङ्ग्ल दोषं निरूपयति। एवमेवम् अस्ति। तत् ब्रह्मापि तत्र कथयति यत् संस्कृत भगवती यदि
भवत्या भारते स्थातव्यं तर्हि अनया सह मैत्री करणीया। एवं अस्माकं भाषा विवाद विषये गीर्वाणी विजयस्य रचना A.R. राजराजवर्म महोदय कृता वर्तते। तत् वस्तुतः मलयालम लिप्यामेव वर्तते, किन्तु भवत्सु कोऽपि देवनागरी लिपौ कर्तुं शक्नोति। अग्रे आगच्छतु। अनन्तरम् ईशदत्त शास्त्री श्री अम्बिकादत्त व्यासानां पुत्रः वर्तते। अतीव 35 वर्षदेशीयः अयं दिवङ्गतः, किन्तु अनेन यत् साहित्यं लिखितं तत्र महान् रौद्ररसः वीररसः वर्तते। पठित्वा रोमाञ्चः अद्यापि भवति। नरोत्तम शास्त्री गांगेय विष्णुकांत शास्त्रीनां नाम भवद्भिः श्रुतं स्यात्। ये उत्तर प्रदेशे राज्यपाल पदे आसन् तेषां पितृचरणाः सन्ति एते नरोत्तम शास्त्री गांगेयाः। एते लण्डन् स्तोत्रम् इति स्तोत्रं लिखितवन्तः। अथ च तदानीं संस्कृतचन्द्रिकायां प्रकाशितम् अभवत्। तत् वस्तुतः क्लेशार्थकः वर्तते। तत् पठन्तु कथं निन्दनं ते कृतवन्तः। अनन्तरं तेपि कारागारे पातिताः। जानकी वल्लभ शास्त्रीणां नाम भवद्भिः श्रुतमेव स्यात्। ते बन्दी जीवने कष्टं नास्ति सुखमस्ति इति 50-अधिक-100 श्लोकेषु प्रतिपादनं वर्तते जानकी वल्लभ शास्त्रीणां। पुनः महर्षि अरविन्दाः एते बन्द्याः। वस्तुतः एते बडौदा नगरे यदा आसन् स्वातंत्र्य संग्रामस्य प्रातिनिध्यं कुर्वन्ति स्म, तदा स्वप्नाविष्टावस्थायाम् एते भारतमातुः दर्शनं कृतवन्तः। भारतमाता आगत्य एतेषां सम्मुखे प्रकटाभूत्। अनन्तरं मातुः स्वरूपं दृष्ट्वा अहं वदामि कीदृशं स्वरूपं तस्याः आसीत्। तदानीं नरासिमालां नृकपालकाञ्चीं स्वप्ने एते पश्यन्ति। एते महान्ताः योगिनः साक्षात्कृतधर्माणाः ऋषयः। अतः एते यादृशं स्वरूपं दृष्टवन्तः तद् वर्णयन्ति। नरासिमालां नृकपालकाञ्चीं मृगोदराक्षीं क्षुदितां दरिद्रां पृष्ठे व्रणाङ्काम् असुरप्रतोदैः सिंहीं नदन्तीमिव हन्तु कामाम्। एतादृशी भारतमाता स नरासिमालां धृत्वा सम्मुखे उपस्थिता अस्ति। नृकपालकाञ्ची तस्याः कटप्रदेशे वर्तते। एवं भयंकर स्वरूपिणी या माता वर्तते भारतमाता। सा सम्मुखे उपस्थिता भवति। अत्र व्यंजना कस्य वर्तते। अस्माकं ये भारतीयाः सन्ति बुभुक्षिताः म्रियन्ते, आङ्ग्लैः दण्डिताः अपि भवन्ति, मरणमेव तेषां शरणमस्ति। एतादृशं स्वरूपं भारतमातुः महर्षिणा अरविन्देन निरूपितं वर्तते। तद्दृष्ट्वा ऋषिरपि अयं भीतो भवति, पृच्छति भवती का। तदानीं भारतमाता वदति, सा पृच्छति का भाति नक्तं हृदये कराली कर्माणि किं ब्रूहि नमोस्तु भूभीमे मया किं करणीयम् इति वदतु इति स्वप्नाविष्टावस्थायां महर्षि अरविन्दः यदा पृच्छति तदा सा वदति, मातासि भोः पुत्रक भारतानां सनातनानां त्रिदशप्रियाणां सक्तो नयान् पुत्र विधिर्विपक्षा कालोऽपि नाशयितुं यमो वा। एवं अस्माकं भारतीयानां सः सनातनत्वं सा निरूपयति भारतमाता। अनन्तरं वदति अस्माकं यानि विवादकारणानि सन्ति, कश्चन वदति अहम् अंगदेशीयः, कश्चन वदति अहं बङ्गदेशीयः, कश्चन वदति अहं जातिभेदः अस्मासु वर्तते। तत्सर्वं भारतमाता निराकरोति। सा वदति यत् इदं सर्वतः प्रथमं भवन्तः सर्वे मम पुत्राः सन्ति, अतः भवद्भिः सर्वैः मिलित्वा एतेषाम् आङ्ग्लानां संहारः करणीयः। बहु सम्यक्तया भो अवन्त्या मगधाश्च वङ्गा अंगा कलिंगा कुरवश्च सिंधो भो दाक्षिणात्या श्रुतान्ध्रचौला वसन्ति ये पंचनदेषु धीरा ये के त्रिमूर्तिं भजतैकमीशं ये चैकमूर्तिं यवना मदीया माता वै वस्तनयानि सर्वान् निद्रां विमुञ्चत् भमये शृणुध्वम्। एवं काव्यम् अतीव उत्कृष्टं काव्यं वर्तते। 90 पद्यानि तत्र सन्ति। इदानीम् आङ्ग्लभाषा अनुवादेन सह पाण्डिचेरी आश्रमात् प्रकाशितं वर्तते। पूर्वं कारागारे लिखितम् अभवत्, अतः एतैः प्रतिबन्धीकृतम् आसीत्। एका एव प्रतिः आसीत्। कथञ्चित् तैः पुनः स्मरणं कृत्वा तस्य सम्पादनं विहितम् अरविन्द घोष महोदयैः। एतादृश
पंडिता क्षमाराव महोदयायाः नाम यदि न स्मर्यते तर्हि तु एतद् अपूर्णमेव भविष्यति। सत्याग्रह गीता इति अस्माकं महर्षि अरविंद प्रणीताया भवानी भारती वर्तते। तत्र यथा स्वतंत्रता संग्राम महाभारत युद्धे भगवता कृष्णेन उपदिष्टा गीता तत्र वर्तते, तथैव इयं स्वतंत्रता संग्रामस्य गीता रूपेण प्रतिष्ठिता वर्तते क्रांतिकारिणां समाजे। तथैव सत्याग्रह गीता, उत्तर सत्याग्रह गीता इत्यादीनि बहूनि महाकाव्यानि रचितानि पंडितया क्षमारावदेभ्या। तत्र अष्टादश सर्गेषु अस्माकं स्वातंत्र्य संग्रामस्य इतिहासः 30 शतके 1930 मध्ये लिखितं। तदानीम् आङ्ग्लानां विरोधः तत्र आसीत्, तथा भारतवर्तीयः कोऽपि प्रकाशकः प्रकाशयितुं सिद्धः नाभवत्। अतः तासां पतिः महान् चिकित्सकः आसीत्। प्रेरिस् नगरात् तस्य 31 शतके 1931 मध्ये प्रकाशितम् अभवत्। अतीव विस्तारः तत्र वर्तते। भवन्तां कृते केवलं सूचनाः एव मया दीयन्ते, यतोहि पुनः अस्माकं रामनाथ पाठकः प्रणयी अयं चलचित्रेषु अपि भोजपुरी गीतानि लिखितवान्। महान् संस्कृतस्य विद्वान् आसीत्, अथ च प्राध्यापकोऽपि आसीत् कस्मिन्नपि महाविद्यालये। सः क्रान्तिकारिणः प्रेरयितुं बहूनि गीतानि लिखितवान्। अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयात् राष्ट्रवाणी इति नाम्ना सः सङ्ग्रहः प्रकाशितः वर्तते। तत्र पश्यन्तु, अहमस्मि रणभेरीरवः प्रतिपक्ष हृदय विदारकः मदमत्त कुंजर मारकः पविपरुष हृदय स्पन्दनो वननन्दनः कंठीरवः इत्येव एतादृशं किमपि अस्ति। पुनः हरिदत्त पालीवालः, अहं घटिकायन्त्रं द्रष्टुं न पारयामि, यदि कालः भवति सूचनीयः। हरिदत्त पालीवाल निर्भय महोदयः आसन्। एते सुभाष चंद्र बोसस्य दले आसन्। एतैः बहूनि गीतानि लिखितानि। अलीगढ़ बम कांडे च मेरठ बम कांडे एतेषां महती भूमिका अभवत्। अटलक्रान्तेर्गायत गीतं प्रलय ताण्डवं मण्डयत शान्तं गङ्गनं विक्षोभ्यत द्विषतां हृदयं कम्पयत। स्वतन्त्रता प्राप्त्यनन्तरमपि अयं महानुभावः आसीत्। यस्मिन् दिने स्वतन्त्रता अस्माभिः लब्धा, भारतस्य विभाजनम् अभवत्, तदापि अयं गीतं गीतवान्। स्वतन्त्रता समागता सुराजता तु नागता। सुराजता प्राप्त्यर्थम् अस्माभिः बहु किमपि करणीयम् इति एतेषां गीतं वर्तते। पुनः तदानीम् अहं उक्तवान् यत् आङ्ग्लैः सुमहान् प्रयासः क्रियते स्म। यदि कोऽपि तेषां विषये लिखति, विरुद्धं लिखति, तर्हि एते किं कुर्वन्ति स्म, तस्य कृतेः हरणं कुर्वन्ति, लेखकं च कारागारे पातयन्ति स्म। तदानीं काश्याम् आसन् एके महान्तः पण्डिताः। बंगलोर समीपे यसर गट्टा इति नाम कश्चन ग्रामः वर्तते। तत्र आसन् गंगाधर शास्त्री च पादाः। ते अलिविलासी संलाप नाम्ना एकं काव्यं लिखितवन्तः। तत्र वेदान्त शास्त्रस्य व्यावहारिकीं, प्रातिभासिकीं अथ च पारमार्थिकीं सत्ताम् आश्रित्य अलिं नायकीकृत्य, भ्रमरम् एकं नायकीकृत्य काव्यं तैः प्रणीतं। तत्र वस्तुतः आंग्लानां विरोधः एव प्रतिपाद्यः। अये विलासिन् नहि विद्यते मे रसालसालेऽभिनिवेशलेशः असक्तचेता जनकाननोद्यत सर्वागमोत्थं रसमाद्रियेऽहम् इति। असक्तचेता न सक्तं चेता मनो यस्य सः असक्तचेताः। तो आंग्लानाम् अस्माकं मन अस्मासु कुत्रापि प्रीतिः नासीत्, केवलं धनहरणे प्रीतिः आसीत्। जनकाननोद्यत अस्य द्विधा विभागः कर्तुं शक्यते। जनानां काननेषु क्षेत्रेषु उद्यन्तः वृद्धिं गच्छन्तः ये सर्वे अगमाः वृक्षाः सस्यानि तेषां रसम् अहम् आद्रिये इति तेषाम् आशयः आसीत्। किन्तु यदा वादः प्रचालितः न्यायालये यत् एवं लिखितवान् अस्ति, तदा पंडित पिङ्गली वेङ्कय्या महोदयः एतेषां चित्रम् अस्माकं राष्ट्रध्वज निर्माणं यः करोत् सः कृषक वैज्ञानिकः आसीत् इति सत्यं। किन्तु तस्य पिता महान् संस्कृतज्ञः आसीत्। अयमपि संस्कृतस्य छात्रः अभवत् कदाचित्। संस्कृते तस्य महत् वैदुष्यम् आसीत्। अनन्तरम् एकमेव तथ्यं वदामि। मथुरा प्रसाद दीक्षित महोदयः काश्याम् अधीत्य एकिसन् महाविद्यालये लाहौर नगरे आङ्ग्लान् पाठयति स्म। अनन्तरं तस्य अन्तःकरणे
ज्ञानमुदपद्यत यत् एते न पाठनीयाः अतः सः स्वातन्त्र्यसङ्ग्रामे प्रवृत्तः अभवत्। अनन्तरं 37 ऊनविंशशतके 1937 वर्षे तेन भारत विजयमिति नाटकं प्रणीतं। तत्र भारतं स्वतन्त्रतया उद्घोषितम्। अस्माकं स्वतन्त्रता 47 ऊनविंशशतके तथा 10 वर्षाणि पूर्वं तेन सः ग्रन्थः तद् नाटकं प्रणीतं। तस्य लोके सर्वत्र मञ्चनं भवति स्म। अनन्तरं तेन सः आङ्ग्लैः तत्र कारागारे पातितः, बहु किमपि अभवत्। अनन्तरं स्वतन्त्रता प्राप्त्यनन्तरं तस्य नाटकस्य मञ्चनम् अभवत्। अस्माभिः पूर्वस्मिन् वर्षे बहुत्र स्वतन्त्रतायाः सङ्ग्रामे स्वतन्त्रता संग्रामस्य अमृत महोत्सवे तस्य नाटकस्य मञ्चनं बहुत्र कृतं। तो एवं 10 वर्षेभ्यः पूर्वमेव संस्कृतज्ञाः भारतवर्षस्य स्वातन्त्र्यम् उद्घोषितवन्तः। एतादृशाः अस्माकं ये आचार्याः आसन् ते एकम् आचार्यं सुकविम् आश्रित्य तस्य कृतिम् आश्रित्य वस्तुतः प्रबन्धाः लेखितुं शक्यन्ते, किन्तु इदानीम् अनुसन्धानं प्रचलति। एते सुलभतया न लभ्यन्ते, अतीव श्रमः वर्तते। अस्माकं पत्रिकाणां ये अङ्काः सन्ति तेपि अङ्काः इदानीं दुर्लभाः एव सन्ति। क्वचित् ब्रिटेन् आफीस् मध्ये, इण्डिया लैब्ररी मध्ये अथवा क्वचित् लभ्यन्ते, सर्वत्र तेषाम् उपलब्धिः नास्ति। अतः अस्माभिः सर्वैः एकीभूय, अस्माकं कोऽपि नाम न गृह्णाति यत् कोऽपि संस्कृतज्ञः स्वतन्त्रता संग्रामे भागं गृहीतवान्। अहं वदामि यत् संस्कृत संरक्षणस्य यत् आन्दोलनम् आरब्धम् अभूत् तदेव स्वातन्त्र्य संग्रामत्वेन कालान्तरे परिणमत्। बहूनां नामानि अत्र सन्ति, किन्तु चिटिका दत्ता वर्तते। अतः सूचनामात्रं दत्त्वा भविष्यस्य अहं सर्वेषां संस्कृत भारत्याः मम कृते यो हि अवसरः प्रकल्पितः तस्य कृते अहं संस्कृत भारत्याः ये अधिकारिणः सन्ति तेषां श्रीचरणेषु प्रणिपत्य भूयः आधमर्ण्यं विज्ञापयामि। विशिष्य कामत महोदयाः ये सन्ति, श्रीश देव पुजारी महोदयाः सन्ति, पुनः मम प्रेरकः अस्माकं विजय कुमार मेनन महोदयः, यः सर्वदा अस्मिन् विषये कार्यं करणीयम् इति प्रेरयति स्म। अहं पुनः भवद्भ्यः सर्वेभ्यः धन्यवाद ततिः विदीर्य विरमामि। धन्यवादः। अस्मिन् सत्रे महोदयः यस्य विषयोपरि उद्बोधनं कृतवान् तेन विषयेण सम्बद्धम् एकं पुस्तकमपि लिखितवान् अस्ति। तस्य पुस्तकस्य नाम अस्ति स्वाधीनता संग्रामवीराः संस्कृतोपासकाः। अस्य पुस्तकस्य विमोचनाय अहं कार्यक्रमस्य अध्यक्षतां कुर्वन्तं प्रोफेसर चन्द्रकान्त रागेट महोदयं, संस्कृत भारत्याः अखिल भारतीयाध्यक्षं प्रोफेसर गोपबन्धु मिश्र महोदयं च प्रार्थये। एतत् पुस्तकं केन्द्रीय संस्कृत विश्वविद्यालय नवदेहलीतः प्रकाशितः अस्ति। पुनः अस्माकम् अग्रिम सत्रम् अस्ति